और आम आदमी के लिए पंचराज्येभ्यः विधानसभा निर्वाचनानां सज्जताः तीव्रीभूताः। मुख्य निर्वाचनायुक्तस्य राजीव कुमारस्य नेतृत्वे निर्वाचनायोगस्य 20 सदस्यीयं दलं मिजोरम निरीक्षणे आगामि विधानसभानां निर्वाचनानां भविष्यति व्यापक समीक्षाम्। रक्षामंत्री राजनाथ सिंहः अद्य नवदिल्ल्यां केन्या देशस्य मन्त्रिमण्डल सचिवेन सह करिष्यति वार्तां। देशयोः मिथः रक्षा सहयोगान् दृढान् कर्तुं भविष्यति चर्चा। दिल्ल्यां G20 शिखर सम्मेलनाय सिद्धताः तीव्रगत्या जायन्ते। नवदिल्ल्यां पालिका परिषदा सहैव अन्याः संस्थाः दिल्लीनगरं सुन्दरं कर्तुं कार्यरताः। स्वास्थ्य मन्त्रालयेनापि चिकित्सापत्स्थितौ संरक्षणार्थं सर्वे उपायाः प्रकल्पिताः। इस्लामाबाद स्थितः उच्चन्यायालयः अद्य तोशाखाना इत्यस्मिन् भ्रष्टाचार प्रकरणे पाकिस्तानस्य पूर्वप्रधानमन्त्रिणं इमरान खानं विरुध्य दण्डश्रवणनिर्णयं श्रावयितुं शक्नोति। सत्रन्यायालयेन तावत् 3 वर्षार्थं दण्डः उद्घुष्टः आसीत्। हॉकी क्रीडायाः ऐन्द्रजालिकस्य मेजर ध्यानचन्द्रवर्यस्य जयन्ती अद्य। ओलम्पिक क्रीडासु भारताय सततं 3 स्वर्णपदकं विजितवान्। ध्यानचन्द स्मृतौ अद्य देशः आमानयति खेलदिवसम्। अथ अद्य अस्ति एकतायाः सांस्कृतिक समृद्धेः च प्रतीकभूतम् ओणम् इति पर्व। 10 दिनव्यापिने एतस्मै ओणम् पर्वणे केरल तमिलनाडुवासिषु अत्यन्तम् उत्साहः। राष्ट्रपतिना उपराष्ट्रपतिना च प्रकटिताः शुभकामनाः। अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। मध्यप्रदेश, छत्तीसगढ़, तेलंगाना, मिजोरम, राजस्थान इत्येतेषु 5 राज्येषु अक्टोबर-नवंबर मासयोः विधानसभा निर्वाचनानि आयोजयिष्यन्ते। तत्र राज्येषु विधानसभा निर्वाचनेभ्यः सजवं सज्जताः समाचर्यमाणाः सन्ति। अत्र क्रमे मुख्य निर्वाचनायुक्तस्य राजीव कुमारस्य नेतृत्वे निर्वाचनायोगस्य 20 सदस्यीयं दलं 3 दिनेभ्यः मिजोरम स्थलस्य यात्रायै तत्र सम्प्राप्तमस्ति। दलेन मिजोरम स्थले आगामि विधानसभा निर्वाचनम् आलक्ष्य व्यापक समीक्षा विधास्यते। इतः पूर्वं निर्वाचनायोगस्य अधिकारिणः गते सप्ताहे निर्वाचनस्य सज्जताः समीक्षितुं छत्तीसगढ़ं गतवन्तः आसन्। ध्येयं यत् मिजोरम विधानसभायाः कार्यकालः ऐषमः डिसेम्बर मासस्य 17 दिनाङ्के समाप्नोति। रक्षामंत्री राजनाथ सिंहः अद्य केन्या देशस्य स्वीय समकक्षेण अदन बेयरडुले इत्येतेन समं वार्तां समाचरिष्यति। अदन बेयरडुले इत्येषः 3 दिनात्मिकीं यात्राम् उद्दिश्य भारतं समागतः अस्ति। प्रवासकाले केन्या देशस्य मन्त्रिमण्डल सचिवः गोवा बेंगलुरु नगरयोः भारतीय शिपयार्ड रक्षा उद्योगानां यात्रां करिष्यति इति अनुमीयते। केन्या देशे नवप्रशासने कार्यभार सम्भालनानन्तरं मन्त्रिमण्डल सचिवस्य डुले इत्येतस्य एषा प्रथमा भारतस्य यात्रा अथ केन्या देशस्य सर्वोच्चस्तरीया राजनीतिकयात्रा एषा अस्ति। एतेन यात्रामाध्यमेन द्वयोः देशयोः मध्ये रक्षासहयोगस्य सुदृढीकरणाय नवः मार्गः उद्घटेत् इति आशा। नवदिल्ल्यां G20 समूहस्य शिखर सम्मेलनाय सज्जताः सजवं समाचर्यमाणाः सन्ति। नवदिल्ली पालिका परिषदा समम् अनेकानि संस्थानानि अपि दिल्ल्याः सज्जतायै लग्नानि सन्ति।
राजधान्यां दिल्ल्यां G20 शिखरसम्मेलनस्य आयोजनम् आगामिमासस्य 9 दिनाङ्कतः समारप्स्यते। सम्मेलनं ध्यात्वा शिखरसम्मेलनेन सम्बद्धाः मार्गाः पुष्पपादपैः सज्जिताः सन्ति। प्रायः 4 लक्षं पादपाः मार्गेषु स्थापिताः सन्ति। शिखरसम्मेलनाय राजधान्याम् ऐतिहासिकस्मारकाणां सज्जताः अपि विधीयमानाः सन्ति। अत्रान्तरे स्वास्थ्यमन्त्रालयेन अपि चिकित्सापत्स्थितिं सम्मुखीकर्तुं विशेषप्रबन्धाः प्रकल्पिताः सन्ति। नवदिल्ल्याम् अखिलभारतीयायुर्विज्ञानसंस्थाने राममनोहर लोहिया चिकित्सालये च अतिरिक्तसुविधानां प्रापणार्थं व्यवस्था प्रकल्पिता अस्ति। एतदतिरिच्य प्रगतिमैदाने G20 शिखरसम्मेलनस्य आयोजनस्थलेषु विश्रामगृहेषु च चिकित्सादलानि नियोजयिष्यन्ते, यत्र वैदेशिकाः प्रतिनिधयः स्थास्यन्ति। इस्लामाबादोच्च न्यायालय तोषाखाना भ्रष्टाचार प्रकरणे अद्य पूर्वप्रधानमन्त्रिणः इमरान खानस्य याचिकायां निर्णयः श्रावयिष्यते। अत्र प्रकरणे इमरान खानः 3 वर्षात्मक कारागारदण्डेन दण्डितः आसीत्। इमरान खानः एतं दण्डं विरुध्य स्वीयस्य 3 वर्षात्मकस्य कारागारपरस्य दण्डनिलम्बनस्य याचिकाम् अध्यर्थितवान् आसीत्। अत्र याचिकायाम् उक्तमासीत् यत् स्वात्मानं रक्षणस्य अधिकारप्रदानं विनैव इमरान खानः दोषित्वेन सिद्धः अस्ति। हॉकी क्रीडायाः ऐन्द्रजालिकः कथ्यते मेजर ध्यानचन्द वर्यः। तस्य एव अद्य जयन्ती अस्ति। ओलम्पिक क्रीडासु भारताय सततं 3 वारं सः स्वर्णपदकं विजितवान् आसीत्। तदीय स्मृतौ अद्य देशः खेलदिवसम् आमानयति। हरियाणा राज्यस्य मुख्यमन्त्री मनोहर लालः विधानसभायाः निर्वाचनात् प्राक् बृहत्तमघोषणां कृतवान्। हरियाणायां ग्रुप A-B इत्येतयोः विशिष्टसमूहवर्गयोः प्राशासनिकसेवासु पदोन्नतौ अनुसूचितजात्यै आरक्षणं प्रदास्यते। अत्र क्रमे मुख्यमन्त्री उक्तवान् यत् पदोन्नतौ अनुसूचितजात्यै 20% आरक्षणं प्रदास्यते। उपमुख्यमन्त्री दुष्यन्तः चौटालाः मुख्यमन्त्रिणः निर्णयं प्रशंसितवान्। तत्रैव परिवहनमन्त्री मूलचन्दः शर्मा अपि निर्णयम् अवलम्ब्य मुख्यमन्त्रिणं प्रति आभारं व्यक्तवान्। उक्तनिर्णयस्य उद्देश्यम् उच्चस्तरीयेषु प्राशासनिकपदेषु सर्वाभ्यः आरक्षितश्रेणीभ्यः पदोन्नतेः अवसरवर्धनम् अस्ति। मैं सबसे पहले नू के नागरिकों की बहुत बहुत उनका आभारी हूं और साथ ही और बहुत से संगठन जिनकी ओर से विषय था कि एक यात्रा निकलनी चाहिए, हमने उनको अपील की थी कि जिस प्रकार का यह समय है, इस समय सब मंदिरों में जलाभिषेक के कार्यक्रम हों, यात्रा पर बहुत आग्रह न किया जाए। तो मैं उन सबको धन्यवाद और बधाई देता हूं, आभार प्रकट करता हूं कि जिन्होंने हमारी बात मान करके और इस प्रकार का कोई कार्यक्रम बड़ा न करके और जलाभिषेक के कार्यक्रम के लिए बाहर से कुछ 15-20 संत गए थे, कुछ वहाँ के विश्व हिंदू परिषद के कार्यकर्ता, बजरंग के कार्यकर्ता, ऐसे सब संस्थाओं ने बहुत संयम से सारा काम लिया और शांतिपूर्वक आज दिन का वो कार्यक्रम जलाभिषेक का ये पूर्ण हुआ है। संस्कृत सप्ताहः देशे आचर्यमाणः अस्ति। ऐषमः अगस्त मासस्य 27 दिनाङ्कात् सितम्बर मासस्य 2 दिनाङ्कं यावत् संस्कृत सप्ताहः अस्ति। अत्र उपलक्ष्ये देशे विविधाः कार्यक्रमाः आयोज्यन्ते। अस्मिन् क्रमे एव राजस्थानस्थिते जगद्गुरु रामानन्दाचार्य संस्कृत विश्वविद्यालये संस्कृतकार्यक्रमः अनुष्ठितः। कार्यक्रमस्य आध्यक्ष्यं कुर्वन् कुलपतिः प्रोफेसर रामसेवकः दुबे वर्यः उक्तवान् यत् संस्कृतभाषायां लिखितेषु ग्रन्थेषु आधुनिकज्ञानस्य विज्ञानस्य च सूत्राणि सन्ति। वैज्ञानिकानामपि कथनमस्ति यत् अन्तरिक्षविज्ञानाय संस्कृतभाषा सर्वाधिकसहयोगिनी भाषा अस्ति। संस्कृतस्य अस्तित्वरक्षणाय च हिन्दीं समेत्य सर्वभारतीयभाषाणां संरक्षणम् आवश्यकम् अस्ति। तत्रैव संस्कृतशिक्षानिदेशकः प्रोफेसर भास्कर शर्माः संस्कृते नवाचारं कर्तुं सबलम् आह्वानं कृतवान्। सः उक्तवान् यत् वेदान्त आयुर्वेदादिग्रन्थैः सह ज्योतिषग्रन्थेषु अपि आधुनिकपद्धत्याः शोधः भवितव्यः।
राजस्थान संस्कृताकादम्याः अध्यक्षा डॉक्टर सरोज कोचरवर्या अपि तत्र विद्यार्थिनः सम्बोधितवती। अत्रावसरे प्रोफेसर भास्कर शर्मणे डॉक्टर सरोज कोचरवर्यायै बजरंगलाल तापडियावर्याय च संस्कृतक्षेत्रे उल्लेखनीयं कार्यं कर्तुं संस्कृतसेवा सम्माननमपि उपायनीकृतम्। समारोहे प्रतिभाशाली छात्राभ्यः अपि प्रमाणपत्रं प्रदत्तम्। कार्यक्रमस्य सञ्चालनं शास्त्री कोसलेन्द्र दासेन, धन्यवादज्ञापनं च कुलसचिवेन भंवरलाल मेहरड़ा इत्यनेन कृतम्। केन्द्रीय मंत्री अनुराग सिंह ठाकुरः पटियाला इत्यत्र NIS इति राष्ट्रीय खेल संस्थाने प्रायः 13 कोटिरूप्यकैः विहितानां कार्याणाम् उद्घाटनं कृतवान्। सः उक्तवान् यत् प्रशासनं राज्ये क्रीडा संवर्धनाय सर्वथा प्रयासरतम् अस्ति। मुझे बताते हुए प्रसन्नता है कि NIS पटियाला में आज लगभग 13 करोड़ रुपए के कामों का उद्घाटन किया गया और इसके साथ साथ 36 करोड़ के कार्य अभी चल रहे हैं और 24 करोड़ के नए कार्य यहाँ के लिए स्वीकृत हुए हैं। जो आज उद्घाटन किए गए उसमें देश का हमारा सबसे बड़ा, अगर मैं एक तरह से कहूँ, वेट लिफ्टिंग का हॉल और उसमें लेटेस्ट सुविधाएं और इक्विपमेंट, करोड़ों रुपए के इक्विपमेंट लगाकर हमने उसको तैयार किया है। वहीं पे सिल्वर जुबली अकोमोडेशन, उसका रेनोवेशन करके उसको सुपुर्द किया, जिसमें लगभग 2.25 करोड़ रुपए खर्च हुए। और गोल्डन जुबली हॉल जो हॉस्टल जो है, जहाँ 12 कमरे हैं कोचेस के लिए, उनको भी रेनोवेट किया गया है। जो गेस्ट हाउस है उसकी भी रेनोवेशन की गई। देशे ओणम पर्व सोत्साहं समाचर्यमाणम् अस्ति। अत्रावसरे दक्षिणभारतस्य केरल तमिलनाडु राज्ययोः निवसन्तः जनाः सविशेषम् उत्साहिताः सन्ति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः, उपराष्ट्रपतिः जगदीप धनखडवर्यः च ओणम पर्व आलक्ष्य शुभकामनाः प्रदत्तवन्तौ। पर्व एतत् 10 दिनानि यावत् आचर्यते। नूतनसस्यानाम् आरम्भस्य प्रतीकभूतम् एतत् पर्व केरलस्य समृद्धेः सांस्कृतिकरिक्थस्य परम्परायाः च उदाहरणत्वेन अस्ति। एतत् पर्व प्रकृतिं प्रति आभार व्यक्तीकरणस्य अपि अवसरः अस्ति। केरलराज्ये प्रत्येकं वर्गस्य, जातेः, धर्मस्य च जनाः एतत् पर्व उत्साहेन आचरन्ति। सामाजिकसौहार्दस्य अपि सन्देशं ददाति एतत् पर्व। एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।